कदा शङ्खक्षेत्रे कळिकळितगङ्गाविलसिते कदा बङ्गाम्बोधे स्वरसुललिते तीरपुलिने सुभद्रामध्यस्थं स्वजनबलभद्रेण सहितं जगन्नाथं दृष्ट्वा जननमिह मन्ये मधुमयम्। कदा नीलचक्रे विलसति पताका सपदिजा तया क्षिप्तप्राणः विबुधशरणः क्लान्तकरणः पुरीं गत्वा स्थित्वा गहनगरुडस्तम्भनिकटे जगन्नाथं दृष्ट्वा जननमिह मन्ये मधुमयम्। कदा इन्द्रद्युम्ने मधुरमधुरे भक्तविधुरे नरेन्द्रे वा वन्दे नरपतियसः सिक्तसलिले। कदा स्नानं कृत्वा परममहसा नम्रशिरसा जगन्नाथं दृष्ट्वा।